श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तन् तेषां के योगवित्तमाः ॐ श्री तालवेशाखिरावतु श्री श्री परमात्मने नमः ॐ परमात्मने नमः श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता गीता श्रीमद् भगवद् गीता अथ आपक्कन महाप्राणाक्षमु थ अध अनि धा पलककूडतु अथ द्वादशो तालव्यशो दीर्घमतो शो ध्यायः महाप्राणक्षमुकि यावत्तु दीर्घमु ध्यायः अथ द्वादशो ध्यायः अर्जुन उवाच अर्जुन उवाच एवं सततयुक्ता इकडा ఏకలవ్యలో పలికే ఏ యాతో ఏ అనకూడదు ఏవం సతత యుక్తాయే ఏ యు ఏ యాతో యుక్తాయే ఏ ఏవం సతత యుక్తాయే ఏ భక్త స్వాం మహాప్రాణాక్షము భ భక్తాస్

इको ये, ये चाप्यक्षर चाप्यक्षर मव्यक्तन मव्यक्तन् अनुस्वर्म मव्यक्तन ये चाप्यक्षर चाप्यक्षरमव्यन् तेषाङ् अनुस्वर्म उङ्गाङ् के के योगवित्तमाः योगवित्तमाः तेषां के योगवित्तमाः पूर्तिश्लोकम् अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तन् तेषां के योगवित्तमाः